श्रीस्तुतिः। श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा यदि। ईशानां जगतोऽस्य वेङ्कटपतेर्विष्णो परां प्रेयसीं त्वद्दच्छस्थलनित्यवासरसिकां तत्शान्तिसंवर्धिनीं पद्मालङ्कृतपाणिपल्लवयुगां पद्मासनस्थां श्रियं वात्सल्यादिगुणोज्ज्वलां भगवतीं वन्दे जगन्मातरं। मानातीतप्रथितविभवां मङ्गलं मङ्गलानां वक्षःपीठे मधुविजयिनो भूषयन्तीं स्वकान्तया प्रत्यक्षानुश्रवि कमहिमप्रार्थिनीनां प्रजानां श्रेयो मूर्तिं श्रियमशरणस्त्वां शरण्यां प्रपद्ये। आविर्भावः कलशजलधावद्वरे वापि यस्याः स्थानं यस्याः सरसिजवनं विष्णुवक्षस्थलं वा भूमा यस्या भुवनमखिलं देवि दिव्यं पदं वा स्तोकप्रज्ञैरणवधिगुणा स्तूयसे साकर्थं त्वं स्तोतव्यं दिशति भवती देहिभिः स्तूयमाना तामेव त्वामेतरगतिः स्तोतुमां शंसमानः सिद्ध्वारम्भः सकलभुवनश्लाघनीयो भवेयं सेवापेक्षो तव चरणयोः श्रेयसे कस्य न स्यात् यत्सङ्कल्पद्भवति कमले यत्र देहिन्यमीषां जन्मस्थेम प्रलयरचना जङ्गमा जङ्गमानां तत्कल्याणं किमपि यमिना मेकलक्ष्यं समादौ पूर्णं तेजः स्फुरति भवति पादलाक्षारसाङ्कं निष्प्रत्यूह प्रणयघटितं देवि नित्यानपायं विष्णुस्त्वं चेत्यनवधिगुणं द्वन्द्वमन्योन्यलक्ष्यं शेषश्चितं विमलमनसां मौलयश्च श्रुतीनां सम्पद्यन्ते विहरणाविधौ यस्य शय्याविशेषः उद्देश्यत्वं जननि भजतो रुञ्जितोपाधिगन्तं प्रत्यग्रूपे हविषि युवयोरेकशेषत्वयोगात् पद्मे प्रत्युस्तव च निगमनैर्नित्यमन्विष्यमानो नावच्छेदं भजति महिमा नर्तयन्मानसं नः पश्यन्तीषु श्रुतिषु परितः सूरिबृन्देन सार्धं मध्ये कृत्य त्रिगुणफलकं निर्मितस्थानभेदं विश्वाधीशप्रणयिनी सदा विभ्रमद्यूतवृत्तौ ब्रह्मेशाद्या ददति युवयोरक्ष शारप्रचारम् अस्येषाना त्वमसि जगतः संश्रयन्ती मुकुन्दं लक्ष्मीः पद्मा जलधितनया विष्णुपुतीन्द्रिरेति यन्नामानि श्रुतिपरिपाणान्येव मावर्तयन्तो नावर्तन्ते दुरितपवनप्रेरिते उन्मचक्रे जन्मचक्रे त्वामे बाहु कतिचिदपरे त्वत्प्रियं लोकनाथं किं तैरन्तः कलहमलिनैः किञ्चिदुत्तीर्यमग्रैः त्वत्सम्प्रीत्यै विहरति हरौ सम्मुखीनां श्रुतीनां भावारूढो भगवति युवां दम्पती दैवतं नः आपत्नान्ति प्रशमनविधौ बद्धदीक्षस्य विष्णो राचक्युस्त्वां प्रियसहचरी मयिकम्पयोपन्नां प्रादुर्भावैरपि समतनुः प्राद्वमन्वीयसे त्वं दूरे क्षिप्तैरिव मधुरता दुग्धरा शेस्तरङ्गैः दत्ते शोभां हरिमरकते तावकी मूर्तिराद्या तन्वी तुङ्गस्तनभरणता तप्तजाम्बूनताभा यस्यां गच्छन् युदयवलीयैर्नित्यमानन्दसिन्धा विच्चावेगोल्लसित लहरी विभ्रमं व्यक्तयस्ते आसंसारं विततमखिलं वाग्म्यं यद्विभूति ऊर्ध्वभूतात् कुसुमधनुषः किङ्करो मेरुदण्ड्वा यस्यां नित्यं नयनशतकैरकलक्ष्यो महेन्द्रः पद्मे तासां परिणतिरसौ भावलेशस्वदीतैः अग्रे भर्तुः सरसिजमये भद्रपीठे निषन्ना मम्बोराशेरधिगतसुधा सम्प्लुवादुस्थितां त्वां पुष्पासारस्थगितभुवनैः पुष्कलावर्तकाद्यैः क्लुप्तारब्धाः कनककलशैरभ्यसिञ्चगेन्द्राः आलोक्य त्वाम् अमृतसहजे विष्णुवक्षस्थलस्तां शापाक्रान्ता शरणमगमन् सावरोधा सुरेन्द्राः लब्ध्वा भूयस्त्रिभुवनमतिं लक्षितं त्वत्कटाक्षैः सर्वाकारस्थिरसमुदयां सम्पदं निर्विशन्ति
आर्तत्राणव्रतिभिरमृतां सारनीलाम्बुवाहे रम्भोजानामुषसि मिषतान्मन्तराङ्गैरपाङ्गैः यस्यां दिशि विहरते देवी दृष्टिस्वदीया तस्याम् अहमिकां तन्वते सम्पदोगाः योगारम्भत्वरितमनसो युष्मैकत्यान्त्युक्तं धर्मं प्राप्तुं प्रथममिह ये धारयन्ते धनायां तेषां भूमेर्धनपतिगृहा दम्बरा दम्बुधेर्वा दारा निर्यान्तधिकमधिकं वाञ्छितानां वसूनां श्रेयस्माकः कमलनिलये चित्रमाम्नाय वाचां चूडापीडं तव पदयुगं चेतसा धारयन्तः छत्रच्छाया सुभगशिरसञ्चामर स्मेरपार्श्वाः श्लाघाशब्दश्रवणमुदिताः स्रग्विणः सञ्चरन्ति ऊरीकर्तुं कुशलमखिलं जेतुमादीनरातीन् दूरीकर्तुं दुरितनिबहं युक्तमाद्यामविद्याम् अम्बस्तम्भावधिकजननम् अग्रसीमन्तरेखा मालां वन्ते विमलमनस विष्णुकान्ते दयां ते जाताकाङ्क्षा जननि युवयोरेक सेवाधिकारे मायालीडं विभवमखिलं मन्यमानास्तृतान् प्रीत्यै विष्णोस्तव च कृतिनः प्रीतिमन्तो भजन्ते वेलाभङ्गप्रशमनफलं वैदिकं धर्म सेतुं सेवे देवी त्रिदशमहिला मौलिमालार्चितं ते सिद्धिक्षेत्रं शमितविपदां सम्पदां पादपद्मं यस्मिन्नीशन्नमितशिरसो यापयित्वा शरीरं वर्षितयन्ते वितमसि पदे वासुदेवस्य धन्याः सानुप्रासप्रकटितदयै सान्द्रवात्सल्यदिग्धै रम्भस्निग्धैरम् अमृतं लहरी लब्ध ब्रह्मचर्यैः धर्मे तापत्रयविरचित गाढतप्तं क्षणं मा किञ्चिन् अग्लपितमन गैरान्द्रियेता कटाक्षैः सम्पद्यन्ते भवभयतमी बाणवस्त्वत्प्रसादा भावाः सर्वे भगवति हरौ भक्तिमुद्वेलयन्तः याचे किं त्वामहमति भयशीतलोदारशीला भूयो भूयो दिशसि महतां मङ्गलानां प्रबन्धान् माता देवी तमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननि युवयोरैकलक्ष्यं दयायाः दत्तो युष्मत्परिजनतया देशिकैरप्यतस्त्वं किं ते भूयः प्रियमिति किल स्मेरवक्राविभासि कल्याणानां विकलनिधिः कापि कारुण्यसीमा नित्या मोदा निगमवचसां मौलिमन्दारमाला सम्पद्दिव्या मधुविजयिनः सन्निधत्तां सदा मे सैषा देवी सकलभुवनप्रार्थना कामधेनुः उपचितगुरुभक्तेरुत्थितं वेङ्कटेश त्वत्कलिकुलशनिवृत्त्यै कल्प्यमानं प्रजानां सरसिजनिलयाः स्तोत्रमेतत् पठन्तः सकलकुशलसीमा सार्वभौमा भवन्ति इति श्रीमद्वेदान्तदेशिका विरचिता श्रीस्तुतिः।